ओं कायनाय विमहे तन्नो तो दुर्ग्यचोदयाद ओं दुर्गा नमः ओं शिवाये नमः ओं महालक्ष्मी नमः ओं महागौर्ये नमः ओं चंडिकाये नम ओं नमः नम सर्वलोकेशाये नमः ओं सर्वकर्मफल नमः ओं सर्वतीर्थमयाये नमः ओं पुण्याय नमः ओं देंवोन नमः ओं अयोर ो निजायै नमः ॐ भूमिजायै नमः ॐ निर्गुणाय नमः ॐ ॐ आधारशक्त्यै नमः ॐ मनीश्वर्ये नमः ॐ निर्गमायै नमः ॐ निरहङ्काराय नमः ॐ सर्वगर्वविमर्धिन्ये नमः ॐ सर्वलोकप्रियायै नमः ॐ वान्ये नमः ॐ सर्वविद्यादिदेवतायै नमः ॐ पार्वत्ये नमः ॐ देवमात्रे नमः ॐ मनीषायै नमः ॐ विन्ध्यवासिन्ये नमः ॐ तेजोवत्ये नमः ॐ महामात्रे नमः ॐ कोटिसूर्यसमप्रभाय नमः ॐ देवतायै नमः ॐ वह्निरूपाय नमः ॐ सतेजसे नमः ॐ वर्णरूपिन्ये नमः ॐ गुणाश्रयाये नमः ॐ गुणमध्याये नमः ॐ गुणत्रयविवर्जिताये नमः ॐ कर्मज्ञानप्रदाये नमः ॐ कान्ताय नमः ॐ ॐ सर्वसंहारकारिण्ये े नमः ॐ धर्मज्ञानायै नमः ॐ ॐ धर्मनिष्ठायै नमः ॐ सर्वकर्मविवर्जितायै नमः ॐ कामाक्ष्ये नमः ॐ कामासंहत्ये नमः ॐ ॐ कामक्रोधविवर्जितायै नमः ॐ शांकर्ये नमः ॐ शाम्भव्ये नमः ॐ शान्तायै नमः ओम चंद्र सूर्याज्ञलोचनाय नम ओं ओम नम ओं ओम नम ओं ओम नम ओं जाह्नव्य नम ओं जनपूजिताय नम ओं ओम नम ओं ओम नम ओं ओम शुभाये नम ओं चंद्राथमस्तकाय नम ओं भारत नम ओं ब्रह्म नम ओं कल्पाए नम ओंकारा नम नमः ॐ कृष्णपिङ्गलायै नमः ॐ ब्राह्म्यै नमः ॐ नारायण्यै नमः ॐ रौद्र्यै नमः ॐ चन्द्रामृतपरिस्रुतायै नमः ॐ ज्येष्ठायै नमः ॐ इन्दिरायै नमः ॐ महामायायै नमः ॐ जगत्सृष्ट्याधिकारिन्ये नमः ॐ ब्रह्माण्डगोठसंस्थानायै नमः ॐ कामिन्ये नमः ॐ कमलालयायै नमः ॐ कात्यायिन्य नमः ॐ कलातीतायै नमः ॐ कालसंहारकारिण्यै नमः ॐ योगनिष्ठायै नमः ॐ योगिगम्यायै नमः ॐ तप स्मिन्न्ये नमः ॐ ज्ञानरूपायै नमः ॐ निराकारायै नमः ॐ भक्ताभीष्टफलप्रदायै नमः ॐ भूतात्मिकायै नमः ॐ भूतमात्रे नमः ॐ भूतेशायै नमः ॐ भूतधारिन्ये नमः ॐ स्वधानारीमध्यगतायै नमः ॐ षडाधाराधिवर्धिन्ये नमः ॐ मोहिताय नमः ॐ शुभायै नमः ॐ शुभ्रायै नमः ॐ सूक्ष्मायै नमः ॐ मात्रायै नमः ॐ निरालसाय नमः ॐ निमग्नायै नमः ॐ नीलसङ्कासाय नमः ॐ नित्यानन्दाय नमः ॐ ॐ नमः ॐ पराये नमः ॐ सर्वज्ञानप्रदायै नमः ॐ आनन्दाय नमः ॐ सत्याये नमः ॐ ॐ नमः ॐ सरस्वत्ये नमः ॐ सर्वगताये नमः ॐ सर्वाभीष्टप्रदायिन्ये नमः